श्रीवेङ्कटेशसहस्रनामस्तोत्रम् श्रीवसिष्ठ उवाच भगवन् केन विधिना नामभिर्वेङ्कटेश्वरं पूजयामास तं देवं ब्रह्मा तु कमलैः शुभैः पृच्छामि तानि नामानि गुणयोगपराणि किं मुख्यवृत्तीनि किं ब्रूहि लक्षकाण्यथवा हरेः नारद उवाच नामान्यनन्तानि हरेः गुणयोगानि कानिचित् मुख्यवृत्तीनि चान्यानि लक्षकाण्यपराणि च परमार्थैः सर्वशब्दैरेको ज्ञेयः परः पुमान् आदिमध्यान्तरहितस्तव्यक्तोऽनन्तरूपभृत् चन्द्रार्कवह्नि वाय्वाद्या ग्रहर्क्षानि नभो दिशः अन्वयव्यतिरेकाभ्यां सन्ति नो सन्ति यन्मतेः तस्य देवस्य नाम्नां हि पारं गन्तुं हि कः क्षमः तथापि चाभिधानानि वेङ्कटेशस्य कानिचित् ब्रह्मगीतानि पुण्यानि तानि वक्ष्यामि सुव्रतां यदुच्चारणमात्रेण विमुक्ताघः परं व्रजेत् वेङ्कटेशस्य नाम्नां हि सहस्रस्य ऋषिर्विधिः छन्दोऽनुष्टुप् तथा देवः श्रीवत्साङ्को रमापतिः बीजभूतस्तथोङ्कारो ह्रीं क्लीं शक्तिश्च कीलकम् ॐ नमो वेङ्कटेशायेत्यादिर्मन्त्रोऽत्र कथ्यते ब्रह्माण्डगर्भः कवचमस्त्रं चक्रगदाधरः विनियोगोऽभीष्टसिद्धौ हृदयं सामगायनः अस्य श्रीवेङ्कटेशसहस्रनामस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीवत्साङ्को रमापतिर्देवता ॐ बीजं ह्रीं शक्तिः क्लीं कीलकं ब्रह्माण्डगर्भ इति कवचं चक्रगदाधर इत्यस्त्रं सामगानमिति हृदयम् ॐ नमो वेङ्कटेशायेत्यादिर्मन्त्रः श्रीवेङ्कटेशप्रीत्यर्थे जपे विनियोगः ध्यानं भास्वच्चन्द्रमसौ यदीयनयने भार्या यदीया रमां यस्माद्विश्वश्रुडप्यभूद्यमिकुलं यद्ध्यानयुक्तं सदा नाथो यो जगतां नगेन्द्रदुहितुर्नाथोऽपि यद्भक्तिमान् तातो यो मदनस्य यो दुरितः तं वेङ्कटेशं भजे ऊर्ध्वौ हस्तौ यदीयौ सुररिपुदलने बिभ्रतौ शङ्खचक्रे सेव्यावङ्घ्री स्वकीयावभिदधदरो दक्षिणो यस्य पाणिः तावन्मात्रं भवाब्धिं गमयति भजतामूरुगो वामपाणिः श्रीवत्साङ्कश्च लक्ष्मीर्यदुरसीलसतस्तं भजे वेङ्कटेशम् इति ध्यायन् वेङ्कटेशं श्रीवत्साङ्कं रमापतिं वेङ्कटेशो विरूपाक्ष इत्यारभ्य जपेत्क्रमात् अथ स्तोत्रम् ॐ वेङ्कटेशो विरूपाक्षो विश्वेशो विश्वभावनः विश्वश्रुड्विश्वसंहर्ता विश्वप्राणो विराड्वपुः शेषाद्रिनिलयो अशेषभक्तदुःखप्रणाशनः शेषस्तुत्यक्शेषसायी विशेषज्ञो विभुः स्वभूः विष्णुर्जिष्णुश्च वर्धिष्णुरुत्सहिष्णुः सहिष्णुकः ब्राजिष्णुश्च ग्रसिष्णुश्च वर्तिष्णुश्च भरिष्णुकः कालयन्ता कालगोप्ता कालः कालान्तकोकिलः कालगम्यः कालकण्ठवन्द्यः कालकलेश्वरः शम्भुः स्वयम्भूरम्भोजनाभिः स्तम्भितवारिधिः अम्भोधिनन्दिनी जानिक्षोणाम्भोजपदप्रभः कम्बुग्रीवक्षम्ब
बिम्बरारिरूपक्षम्बरजेक्षणः बिम्बाधरो बिम्बरूपी प्रतिबिम्बक्रियातिगः गुणवान् गुणगम्यश्च गुणातीतो गुणप्रियः दुर्गुणध्वंसकृत् सर्वसुगुणो गुणभासकः परेशः परमात्मा च परं ज्योतिः परागतिः परं पदं वियद्वासाः पारम्पर्यशुभप्रदः ब्रह्माण्डगर्भो ब्रह्मण्यो ब्रह्मसृड्ब्रह्मबोधितः ब्रह्मस्तुत्यो ब्रह्मवादी ब्रह्मचर्यपरायणः सत्यव्रतार्धसन्तुष्टः सत्यरूपी झषाङ्गवान् सोमकप्राणहारी च नीताम्नायोऽब्धिसञ्चरः देवासुरवरस्तुत्यः पतन्मन्दरधारकः धन्वन्तरिः कच्छपाङ्गः पयोनिधिविमन्थकः अमरामृतसन्धाता धृतसम्मोहिनी वपुः हरमोहकमायावी रक्षःसन्दोहभञ्जनः हिरण्याक्षविदारी च यज्ञो यज्ञविभावनः यज्ञीयोर्वी समुद्धर्ता लीलाक्रोडः प्रतापवान् दण्डकासुरविध्वंसी वक्रदंष्ट्रः क्षमाधरः गन्धर्वशापहरणः पुण्यगन्धो विचक्षणः करालवक्त्रः सोमार्कनेत्रः षड्गुणवैभवः श्वेतघोणीघूर्णितभ्रुर्घुर्घुरध्वनिविभ्रमः द्राघीयान्नीलकेशी च जाग्रदम्बुजलोचनः घृणावान् घृणिसम्मोहो महाकालाग्निदीधितिः ज्वालाकराळवदनो महोल्काकुलवीक्षणः सटा निर्भिन्नमेघौघो दंष्ट्रारुग्व्याप्तदिक्तटः उच्छ्वासाकृष्टभूतेशो निःश्वासत्यक्तविश्वश्रुट् अन्तर्भ्रमज्जगद्गर्भोऽनन्तो ब्रह्मकपालहृत् उग्रो वीरो महाविष्णुर्ज्वलनः सर्वतोमुखः नृसिंहो भीषणो भद्रो मृत्युः सनातनः सभास्तम्भोद्भवो भीमः क्षीरो माली महेश्वरः द्वादशादित्यचूडालः कल्पधूमसटाच्छविः हिरण्यकोरस्थलभिन्नखः सिंहमुखो नखः प्रह्लादवरदो धीमान् भक्तसङ्घप्रतिष्ठितः ब्रह्मरुद्रादिसंसेव्यः सिद्धसाध्यप्रपूजितः लक्ष्मी नृसिंहो देवेशो ज्वालाजिह्वान्त्रमालिकः खड्गी खेटी महेश्वासी कपाली मुसलीहली पाशी शूली महाबाहुर्ज्वरज्ञो रोगलुण्ठकः मौञ्जीयुक्छात्रको दण्डी कृष्णाजिनधरो वटुः अधीतवेदो वेदान्तोद्धारको ब्रह्मनैष्टिकः अहीनशयनप्रीतः आदितेयो नघो हरिः संवित्प्रियः सामवेद्यो बलिवेश्मप्रतिष्ठितः बलिक्षालितपादाब्जो विन्ध्यावलिविमानितः त्रिपादभूमिस्वीकर्ता विश्वरूपप्रदर्शकः धृतत्रिविक्रमः स्वाङ्घ्रिनखभिन्नाण्डकर्परः पज्जातवाहिनीधारा पवित्रितजगत्त्रयः विधिसम्मानितः पुण्यो दैत्ययोद्धा जयोर्जितः सुरराज्यप्रदः शुक्रमदहृत्सुगतीश्वरः जामदग्न्यः कुटारी च कार्तवीर्यविदारणः रेणुकायाक्षिरोहारी दुष्टक्षत्रियमर्दनः वर्चस्वी दानशीलश्च धनुष्मान् ब्रह्मवित्तमः अत्युदग्रः समग्रश्चान्यग्रोधो दुष्टनिग्रहः
विश्वामित्रप्रियङ्करः ताटकारिक्सु बाहुज्ञो बलातिबलमन्त्रवान् अहल्याशापविच्छेदी प्रविष्टजनकालयः स्वयंवरसभा संस्था ईशचापप्रभञ्जनः जानकी परिणेता च जनकाधीश संस्तुतः जमदग्नितनुजातयोद्धायोध्याधिपाग्रणीः पितृवाक्यप्रतिपालस्त्यक्तराज्यक् स लक्ष्मणः ससीतश्चित्रकूटस्थो भरताहितराज्यकः काकदर्पप्रहर्ता च दण्डकारण्यवासकः पञ्चवट्यां विहारी च स्वधर्मपरिपोषकः विराधहागस्त्यमुख्यमुनिसम्मानितः पुमान् इन्द्रचापधरः खड्गधरश्चाक्षयसायकः करान्तको दूषणारिस्त्रिशिरस्करिपुर्वृषः ततः शूर्पणखानासाच्चेत्ता वल्कलधारकः जटावान् पर्णशालास्थो मारीचबलमर्धकः पक्षिराट्कृतसंवादो रवितेजा महाबलः शबर्यानीतफलभुक् हनूमत्परितोषितः सुग्रीवाभयदो दैत्यकायक्षेपणभासुरः सप्ततालसमुच्छेत्ता वाली हृत्कपिसंवृतः वायुसूनुकृता सेवस्त्यक्तपम्पः कुशासनः उदन्वत्तीरगक्षूरो विभीषणवरप्रदः सेतुकृद्दैत्यः प्राप्तलङ्कोऽलङ्कारवान् स्वयम् अतिकाय शिरश्चेत्ता कुम्भकर्णविभेदनः दशकण्ठः शिरोध्वंसी जाम्बवत्प्रमुखावृतः जानकीशः सुराध्यक्षः साकेतेशः पुरातनः पुण्यश्लोको वेदवेद्यः स्वामितीर्थनिवासकः लक्ष्मीसरः केलिलोलो लक्ष्मीशोलोकरक्षकः देवकी गर्भसम्भूतो यशोदेक्षणलालितः वसुदेवकृतस्तोत्रो नन्दगोपमनोहरः चतुर्भुजः कोमलाङ्गो गदावान्नीलकुन्तलः पूतना प्राणसंहर्ता तृणावर्तविनाशनः गर्गारोपितनामाङ्को वासुदेवो ह्यधोक्षजः गोपिकास्तन्यपायी च बलभद्रानुजोच्युतः वैयाघ्रनखभूषश्च वत्सजिद्वत्सवर्धनः क्षीरसाराशनरतो दधिपाण्डप्रमर्दनः नवनीतापहर्ता च नीलनीरदभासुरः आभीरदृष्टदौर्जन्यो नीलपद्मनिभाननः मातृदर्शितविश्वास्य उलूखलनिबन्धनः नलकूबरशापान्तो गोधूलिच्छुरिताङ्गकः गोसङ्घरक्षकः श्रीशो बृन्दारण्यनिवासकः वत्सान्तको बकद्वेषी दैत्याम्बुदमहानिलः महाजगरचण्डाग्निक्षकटप्राणकण्टकः इन्द्रसेव्यः पुण्यगात्रः करजिच्छण्डदीधितिः तालपक्वपलाशी च कालीयफणिदर्पः नागपत्नी स्तुतिप्रीतः प्रलम्बासुरखण्डनः दावाग्निबलसंहारी फलाहारी गदाग्रजः गोपाङ्गनाचेलचोरः पाथो लीलाविशारदः वंशगानप्रवीणश्च गोपीहस्ताम्बुजार्चितः मुनिपत्न्याहृताहारो मुनिश्रेष्ठो मुनिप्रियः गोवर्धनाद्रिसन्धर्ता सङ्क्रन्दनतमोपहः सदुद्यानविलासी च रासक्रीडापरायणः वरुणाभ्यर्चितो
गोपी प्रार्थितः पुरुषोत्तमः अक्रूरस्तुतिसम्प्रीतः कुब्जा यौवनदायकः मुष्टिकोरः प्रहारी च चाणूरोदरधारणः मल्लयुद्धाग्रगण्यश्च पितृबन्धनमोचकः मत्तमातङ्गपञ्चास्यः कंसग्रीवानिकृन्तनः उग्रसेनप्रतिष्ठाता रत्नसिंहासनस्थितः कालनेमिखलद्वेषी मुचुकुन्दवरप्रदः साल्वसेवितदुर्दर्शराजस्मयनिवारणः रुक्मिगर्वापहारी च रुक्मिणीनयनोत्सवः प्रद्युम्नजनकः कामी प्रद्युम्नो द्वारकाधिपः मण्याहर्ता महामायो जाम्बवत्कृतसङ्गरः जाम्बूनदाम्बरधरो गम्यो जाम्बवती विभुः कालिन्दी प्रथिता रामकेलिर्गुञ्जावतंसकः मन्दारसुमनो भास्वान् शचीशाभीष्टदायकः सत्राजिन्मानसोल्लासी सत्याजानिक्षुभावहः शतधन्वः रक्षिद्धः पाण्डवप्रियकोत्सवः भद्रप्रियः सुभद्राया भ्राता नाग्नाजिति विभुः किरीटकुण्डलधरः कल्पपल्लवलालितः भैष्मी प्रणयभाषावान् मित्रविन्दाधिपो भयः स्वमूर्तिकेलिसम्प्रीतो लक्ष्मणोदारमानसः प्राग्ज्योतिषाधिपध्वंसी तत्सैन्यान्तकरो मृतः भूमिस्तुतो भूरिभोगो भूषणाम्बरसंयुतः बहुरामाकृताह्लादो गन्धमाल्यानुलेपनः नारदादृष्टचरितो देवेशो विश्वराड्गुरुः बाणबाहुविदारश्चातापज्वरविनाशकः उषोद्दर्शयिता व्यक्तः शिववाक्तुष्टमानसः महेशज्वरसंस्तुत्य क्षीतज्वरभयान्तकः नृगराजोद्धारकश्च पौण्ड्रकादिवधोद्यतः विविधारिच्चलोद्विग्नब्राह्मणेषु दयापरः जरासन्धबलद्वेषी केशिदैत्यभयङ्करः चक्री चैद्यान्तकः सभ्यो राजबन्धविमोचकः राजसूयः विर्भोक्ता स्निग्धाङ्गक्षुबलक्षणः धानाभक्षणसम्प्रीतः कुचेलाभीष्टदायकः सत्त्वादिगुणगम्भीरो द्रौपदीमानरक्षकः भीष्मध्येयो भक्तवश्यो भीमपूज्यो दयानिधिः दन्तवक्त्रशिरश्चेत्ता कृष्णः कृष्णासखः स्वराट् वैजयन्ती प्रमोदी च बर्हि बर्हविभूषणः पार्थकौरवसन्धानकारी दुःशासनान्तकः बुद्धो विशुद्धः सर्वज्ञः क्रतुहिंसाविनिन्दकः त्रिपुरस्त्रीमानभङ्गः सर्वशास्त्रविशारदः निर्विकारो निर्ममश्च निराभासो निरामयः जगन्मोहकधर्मी च दिग्वस्त्रो दिक्पतीश्वरः कल्कीम्लेच्छप्रहर्ता च दुष्टनिग्रहकारकः धर्मप्रतिष्ठाकारी च चातुर्वर्ण्यविभागकृत् युगान्तको युगाक्रान्तो युगकृद्युगभासकः कामारिः कामकारी च निष्कामः कामितार्थतः भर्गो वरेण्यः सवितुक्षाङ्गी वैकुण्ठमन्दिरः हयग्रीवः कैटभारिः ग्राहज्ञो गजरक्षकः सर्वसंशयविच्छेत्ता सर्वभक्तसमुत्सुकः कपर्दी कामहारी च कलाकाष्ठा स्मृतिर्धृतिः अनादिरप्रमेयौजाः प्रधानः सन्निरूपकः निर्लेपो निःस्पृहो सङ्गो निर्भयो नीतिपारगः निष्प्रेष्यो निष्क्रियक्षान्तो निष्प्रपञ्चो निधिर्नयः कर्म्यकर्मी विकर्मी च कर्म्येप्स्युः कर्मभावनः
कर्माङ्गः कर्मविन्यासो महाकर्मी महाव्रती कर्मभुक् कर्मफलदः कर्मेशः कर्मनिग्रहः नरो नारायणो दान्तः कपिलः कामदक्षुचिः तप्ता जप्ता क्षमालावान् गन्ता नेतालयो गतिः शिष्टो द्रष्टा रिपुद्वेष्टा रोष्टा वेष्टा महानटः रोद्धा बोद्धा महायोद्धा श्रद्धावान् सत्यधिक् शुभः मन्त्री मन्त्रो मन्त्रगम्यो मन्त्रकृत् परमन्त्रहृत् मन्त्रभृन्मन्त्रफलदो मन्त्रेशो मन्त्रविग्रहः मन्त्राङ्गो मन्त्रविन्यासो महामन्त्रो महाक्रमः स्थिरधिक् स्थिरविज्ञानः स्थिरप्रज्ञः स्थिरासनः स्थिरयोगः स्थिराधारः स्थिरमार्गः स्थिरागमः निःश्रेयसो निरीहोऽग्निर्निरवध्यो निरञ्जनः निर्वैरो निरहङ्कारो निर्दम्भो निरसूयकः अनन्तोऽनन्तबाहुरुरनन्ताङ्घ्रिरनन्तदृक् अनन्तवक्त्रोऽनन्ताङ्गो अनन्तरूपो ह्यनन्तकृत् ऊर्ध्वरेता ऊर्ध्वलिङ्गो ह्युर्ध्वमूर्ध्वोर्ध्वशाखकः ऊर्ध्व ऊर्ध्वाध्वरक्षी च ह्युर्ध्वज्वालो निराकुलः बीजं बीजप्रदो नित्यो निदानं निष्कृतिः कृतिं महाननीयन् गरिमासु शमाचित्रमालिकः नभःसृन्नभसो ज्योतिर्नभस्वान्निर्नभानभः अभुर्विभुः प्रभुः शम्भुर्महीयान् भूर्भुवाकृतिः महानन्दो महाशूरो महोराशिर्महोत्सवः महाक्रोधो महाज्वालो महाशान्तो महागुणः सत्यव्रतः सत्यपरः सत्यसन्धः सताङ्गतिः सत्येशः सत्यसङ्कल्पः सत्यचारित्रलक्षणः अन्तश्चरो ह्यन्तरात्मा परमात्मा चिदात्मकः रोचनो रोचमानश्च साक्षी शौरिर्जनार्दनः मुकुन्दो नन्दनिष्पन्दः स्वर्णबिन्दुः पुरन्दरः अरिन्दमक्सुमन्दश्च कुन्दमन्दारः सवान् स्यन्दनारूढचण्डाङ्गो ह्यानन्दी नन्दनन्दनः अनसूयानन्दनो अत्रिनेत्रानन्दः सुनन्दवान् शङ्खवान् पङ्कजकरः कुङ्कुमाङ्को जयाङ्कुशः अम्भोजमकरन्दाढ्यो निष्पङ्को गरुपङ्किलः इन्द्रश्चन्द्ररथश्चन्द्रोतिचन्द्रश्चन्द्रभासकः उपेन्द्र इन्द्रराजश्च वागीन्द्रश्चन्द्रलोचनः प्रत्यक् पराक् परं धाम परमार्थः परात्परः अपारवाक्पारगामी पारावारः परावरः सहस्वानर्धदाता च सहनः साहसी जयी तेजस्वी वायुविशिखी तपस्वी तापसोत्तमः ऐश्वर्योद्भूतिकृद्भूतिरैश्वर्याङ्गकलापवान् अम्भोधिशायी भगवान् सर्वज्ञः सामपारगः महायोगी महाधीरो महाभोगी महाप्रभुः महावीरो महातुष्टिर्महापुष्टिर्महागुणः महादेवो महाबाहुर्महाधर्मो महेश्वरः समीपगो दूरगामी स्वर्गमार्गनिरर्गलः नगो नगधरो नागो नागेशो नागपालकः हिरण्मयः स्वर्णरेता हिरण्यार्चिर्हिरण्यदः गुणगण्यक्षरण्यश्च पुण्यकीर्तिः पुराणगः जन्यभृज्जन्यसन्नद्धो दिव्यपञ्चायुधो वशी दौर्जन्यभङ्गः पर्जन्यः सौजन्यनिलयो लयः जलन्धरान्तको भस्मदैत्यनाशी महामनाः श्रेष्ठः श्रविष्टो द्राघिष्टो
गरिष्ठो गरुडध्वजः ज्येष्ठो द्रढिष्ठो वर्षिष्ठो द्राघीयान् प्रणवः पणिं सम्प्रदायकरः स्वामी सुरेशो माधवो मधुः निर्निमेषो विधिर्वेधा बलवान् जीवनं बलिं स्मर्ता श्रोता विकर्ता च ध्याता नेता समो समः होता पोता महावक्ता रन्ता मन्ता खलान्तकः दाता ग्राहयिता माता नियन्तानन्तवैभवः गोप्ता गोपयिता हन्ता धर्मजागरिता धवः कर्ता क्षेत्रकरः क्षेत्रप्रदः क्षेत्रज्ञात्मवीत् क्षेत्री क्षेत्रहरः क्षेत्रप्रिय क्षेमकरो मरुत् भक्तिप्रदो मुक्तिदायी शक्तिदो युक्तिदायकः शक्तियुन्मौक्तिकस्रग्वी सूक्तिराम्नाय सूक्तिगः धनञ्जयो धनाध्यक्षो धनिको धनदाधिपः महाधनो महामानी दुर्योधनविमानितः रत्नाकरो रत्नरोची रत्नगर्भाश्रयक्षुचिः रत्नसानुनिधिर्मौलिरत्नभारत्नकङ्कणः अन्तर्लक्ष्योऽन्तरभ्यासी चान्तर्ध्येयोजितासनः अन्तरङ्गोदयावांश्च ह्यन्तर्मायो महार्णवः सरसः सिद्धरसिकः सिद्धिः साध्यः सदा गतिः आयुः प्रदो महायुष्मानर्चिष्मानोषधीपतिः अष्टश्रीरष्टभागोष्टककुव्याप्तयशो व्रतीम् अष्टापदः सुवर्णाभो ह्यष्टमूर्तिस्त्रिमूर्तिमान् अस्वप्नः स्वप्नगः स्वप्नः सुस्वप्नफलदायकः दुःस्वप्नध्वंसको ध्वस्तदुर्निमित्तः शिवङ्करः सुवर्णवर्णः सम्भाव्यो वर्णितो वर्णसम्मुखः सुवर्णमुखरीतिरः शिवध्यातपदाम्बुजः दाक्षायणी वचस्तुष्टो दूर्वासो दृष्टिगोचरः अम्बरीषव्रतप्रीतो महाकृत्तिविभञ्जनः महाभिचारकध्वंसी कालसर्पभयान्तकः सुदर्शनः कालमेघश्यामः श्रीमन्त्रभावितः हेमाम्बुजसरस्नायी श्रीमनोभाविताकृतिः श्रीप्रदत्ताम्बुजस्रग्वी श्रीकेलिः श्रीनिधिर्भवः श्रीप्रदो वामनो लक्ष्मीनायकश्च चतुर्भुजः सन्तृप्तस्तर्पितस्तीर्थस्नातृसौख्यप्रदर्शकः अगस्त्यस्तुतिसंहृष्टो दर्शिताव्यक्तभावनः कपिलार्चिः कपिलवान् सुस्नाताघविपाटनः वृषा कपिः कपिस्वामी मनोऽन्तः स्थितविग्रहः वह्नि प्रियोर्धसम्भाव्यो जनलोकविधायकः वह्नि प्रभो वह्नि तेजाक्षुभाभीष्टप्रदोयमी वारुणक्षेत्रनिलयो वरुणो वारणार्चितः वायुस्थानकृतावासो वायुगो वायुसम्भृतः यमान्तकोऽभिजननो यमलोकनिवारणः यमिनामग्रगण्यश्च संयमीयमभावितः इन्द्रोद्यानसमीपस्थः इन्द्रदृग्विषयः प्रभुः यक्षराट्सरसीवासो ह्यक्षय्यनिधिकोशकृत् स्वामितीर्थकृतावासः स्वामिध्येयो ह्यधोक्षजः वराहाद्यष्टतीर्थाभिसेविताङ्घ्रिसरोरुहः पाण्डुतीर्थाभिषिक्ताङ्गो युधिष्ठिरवरप्रदः भीम
सीमान्तः करणारूढः श्वेतवाहनसख्यवान् नकुलाभयदो माद्री सह देवाभिवन्दितः कृष्णाशपथसन्धाता कुन्तीस्तुतिरतो दमीं नारदादिमुनिस्तुत्यो नित्यकर्मपरायणः दर्शिता व्यक्तरूपश्च वीणानादप्रमोदितः षट्कोटितीर्थचर्यावान् देवतीर्थकृताश्रमः बिल्वामलजलस्नायी सरस्वत्यम्बुसेवितः तुम्बुरूदकसंस्पर्शजनचित्ततमोपहः मत्स्यवामनकूर्मादितीर्थराजः पुराणभृत् चक्रध्येयपदाम्भोजः शङ्खपूजितपादुकः रामतीर्थविहारी च बलभद्रप्रतिष्ठितः जामदग्न्यसरस्तीर्थजलसेचनतर्पितः पापापहारिकीलालसुस्नाताघविनाशनः नभो गङ्गाभिषिक्तश्च नागतीर्थाभिषेकवान् कुमारधारातीर्थस्थो वटुवेषक् सुमेखलः वृद्धस्य सुकुमारत्वप्रदः सौन्दर्यवान् सुखी प्रियं वदो महाकुक्षिरिक्ष्वाकुकुलनन्दनः नीलगोक्षीरधाराभूर्वराहाचलनायकः भरद्वाजप्रतिष्ठावान् बृहस्पतिविभावितः अञ्जनाकृतपूजावान् आञ्जनेयकरार्चितः अञ्जनाद्रिनिवासश्च मुञ्जकेशः पुरन्दरः किन्नरद्वयसम्बन्धि बन्धमोक्षप्रदायकः वैखानसमखारम्भो वृषज्ञेयो वृषाचलः वृषकाय प्रभेत्ता च क्रीडनाचारसम्भ्रमः सौवर्चलेयविन्यस्तराज्यो नारायणः प्रियः दुर्मेधो भञ्जकः प्राज्ञो ब्रह्मोत्सवमहोत्सुकः भद्रासुरशिरश्चेत्ता भद्रक्षेत्री सुभद्रवान् मृगयाक्षीणसन्नाहः शङ्कराजन्यतुष्टिदः स्थाणुस्थो वैनतेयाङ्गभावितो ह्यशरीरवान् भोगीन्द्रभोगसंस्थानो ब्रह्मादिगणसेवितः सहस्रार्कच्चटाभास्वद्विमानान्तस्थितो गुणी विश्वक्सेनकृतस्तोत्रः सनन्दनवरीवृतः जाह्नव्यादिनदीसेव्यः सुरेशाध्यभिवन्दितः सुराङ्गनानृत्यपरो गन्धर्वोद्गायनप्रियः राकेन्दुसङ्काशनखः कोमलाङ्घ्रिसरोरुहः कच्चपप्रपदः कुन्दगुल्फकः स्वच्छकूर्परः मेदुरस्वर्णवस्त्राढ्यकटिदेशस्तमेखलः प्रोल्लसच्चुरिकाभास्वत्कटिदेशः शुभङ्करः अनन्तपद्मजस्ताननाभिर्मौक्तिकमालिकः मन्दारचाम्पेयमाली रत्नाभरणसम्भृतः लम्बयज्ञोपवीती च चन्द्रश्रीखण्डलेपवान् वरदो अभयदश्चक्री शङ्खी कौस्तुभदीप्तिमान् श्रीवत्साङ्कितवक्षस्को लक्ष्मी संश्रितहृत्तटः नीलोत्पलनिभाकारक्षोणाम्भोजसमानसः कोटिमन्मथलावण्यश्चन्द्रिकास्मितपूरितः सुधास्वच्छोर्ध्वपुण्ड्रश्च कस्तूरीतिलकाञ्चितः पुण्डरीकेक्षणः स्वच्छो मौलिशोभाविराजितः पद्मस्थः पद्मनाभश्च सोममण्डलगोबुधः वह्निमण्डलगः सूर्यः सूर्यमण्डलसंस्थितः श्रीपतिर्भूमिजानिश्च विमलाद्यभिसंवृतः जगत्कुटुम्बजनिता रक्षकः कामितप्रदः अवस्थात्रययन्ता च विश्वतेज
तेजस्वरूपवान् ज्ञप्तिर्ज्ञेयो ज्ञानगम्यो ज्ञानातीतः सुरातिगः ब्रह्माण्डान्तर्बहिर्व्याप्तो वेङ्कटाद्रिगदाधरः वेङ्कटाद्रिगदाधर ॐ नमः इति। एवं श्रीवेङ्कटेशस्य कीर्तितं परमाद्भुतं नाम्नां सहस्रं संश्राव्यं पवित्रं पुण्यवर्धनं श्रवणात् सर्वदोषज्ञं रोगज्ञं मृत्युनाशनं दारिद्र्यभेदनं धर्म्यं सर्वैश्वर्यफलप्रदं कालाहिविषविच्छेदी ज्वरापस्मारभञ्जनं शत्रुक्षयकरं राजग्रहपीडानिवारणं ब्रह्मराक्षसकूष्माण्डभेतालभयभञ्जनं विद्याभिलाषी विद्यावान् धनार्थी धनवान् भवेत् अनन्तकल्पजीवी स्यादायुष्कामो महायशाः पुत्रार्धी सुगुणान् पुत्रान् लभेतायुष्मतस्ततः सङ्ग्रामे शत्रुविजयी सभायां प्रतिवादिजीत् दिव्यैर्नामभिरेभिस्तु तुलसीपूजनात् सकृत् वैकुण्ठवासी भगवत्सदृशो विष्णुसन्निधौ कल्हारपूजनान्मासात् द्वितीय इव यक्षराट् नीलोत्पलार्चनात् सर्वराजपूज्यः सदा भवेत् हृत्संस्थितैर्नामभिस्तु भूयादृग्विषयो हरिः वाञ्छितार्थं तदा दत्त्वा वैकुण्ठं च प्रयच्छति त्रिसन्ध्यं यो जपेन्नित्यं सम्पूज्य विधिना विभुं त्रिवारं पञ्चवारं वा प्रत्यहं क्रमशो यमीं मासादलक्ष्मीनाशः स्यात् द्विमासात् स्यान्नरेन्द्रतां त्रिमासान् महदैश्वर्यं ततः सम्भाषणं भवेत् मासं पठन्यूनकर्मपूर्तिं च समवाप्नुयात् मार्गभ्रष्टश्च सन्मार्गं गतस्वक्स्वं स्वकीयकम् चाञ्चल्यचित्तो अचाञ्चल्यं मनस्वास्थ्यं च गच्छति आयुरारोग्यमैश्वर्यं ज्ञानं मोक्षं च विन्दति सर्वान् कामान् अवाप्नोति शाश्वतं च पदं तथा सत्यं सत्यं पुनः सत्यं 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 न संशयः इति श्रीब्रह्माण्डपुराणे वसिष्ठनारदसंवादे श्रीवेङ्कटाचलमाहात्म्ये श्रीवेङ्कटेशसहस्रनामस्तोत्रं समाप्तम्।